व्याख्या मुद्रां कर सरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिक रुचिरे पुंडरीके निषण्णः अम्लानः श्रीरमृत विशदैरंशभिप्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले संबद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य चतुर्थपादस्य विचारः प्रचलति। अद्य यस्य हलः णेरनिटि इति सूत्रद्वयस्य विचारः जायमानो विद्यते। तत्र एतस्मिन् विषये पूर्वं काशिकाकारः कथं प्रतिपादयति, अनन्तरं भाष्यकारेण कीदृशं व्याख्यानम् अत्र विहितं तत्सर्वं विचारयामः। काशिकाकारः एतस्य सूत्रस्य विषये कथयति, हलः उत्तरस्य य शब्दस्य आर्धातुके लोपः भवति। अर्थात् हलः उत्तरस्य, हलः परस्य, परस्य इत्युक्ते उत्तरस्य, य शब्दस्य इत्युक्ते य इति साचकस्य यकारस्य, न तु केवलं यकारस्य, साचकस्य इति अतएव य शब्दस्य इत्युक्तं वर्तते। य शब्दत्व नाम साचकत्वं, तो तस्य लोपः भवति किं परे, आर्धातुके परे। यथा अत्र प्रयोगः वर्तते वे भिदिता वे भिदितुं, वे भिदिता वे भिदितुं, वे भिदितव्यम्। अत्र अतिशयेन भिनत्ति, पुनर्पुनर्वा भिनत्ति इति विग्रहे भिदिर्त्वैधिकरण इति धातोः अत्र यङ् प्रत्यये द्वित्वे अभ्यासादिकार्ये कृते सति बेभिद्य इति रूपं भवति। धातुसंज्ञायां जातायां बेभिद्य इति यगन्तधातोः अत्र त्रिच प्रत्याहारौ त्रिचौ इति सूत्रेण। एवमेव अत्र कालसमय वेलासु तुमुन् इति सूत्रेण अत्र अथवा अत्र अन्येन वा तुमुन् विधायकेन शास्त्रेण अत्र कार्यं भवति। तत्र अपरं सूत्रं यद् वर्तते तुमुन् विधायकम्, तत् सूत्रमस्ति अत्र वर्तते तुमुन् लवणौ क्रियार्थायां क्रियायां, क्रियायां क्रियार्थायाम्, अत्र सूत्रद्वयम्। तुमुन् लवणौ क्रियायां क्रियार्थायाम् इति सूत्रम् अत्र क्रियार्थक्रियायां भवति। एवं समानकर्तृकेषु तुमुन् इति सूत्रं सामान्य रूपेण भोक्तुमिच्छति इत्यादि अर्थेषु भवति। कालसमय वेलासु तुमुन् इति अत्र काल पद प्रयोग विषय भवति। एवं एतानि सूत्राणि तुमुन् विधायकानि वर्तन्ते।
अत्र तुमुन सर्वोपि तुमुन प्रत्यय अत्र गृह्यते इत्यर्थः। अत्र एवं भेदितव्यम इति तव्यत् प्रत्ययः अथवा तव्य प्रत्ययः। तो अत्र एतेषु प्रत्ययेषु बेभिद्य इति यगन्ताद् विहितेषु सत्सु अत्र आर्धातुकत्वातिडागमे बेभिद्य इ त्रि बेभिद्य इ तुम बेभिद्य इ तव्य इति अवस्था जायते। अत्र सूत्रं भवति। अत्र त्रिच प्रत्ययः तुमुन प्रत्ययः तव्यत् प्रत्ययः अथवा तव्य प्रत्ययः एते सर्वेपि अर्धातुक संज्ञकाः अर्धातुकं शेष इति सूत्रेण। तेषु परेषु अत्र बेभिद घटकस्य दकारस्य हलः उत्तरस्य यकार संघातस्य अत्र लोपः भवति। तेन वर्ण सम्मेलनाधिकार्ये स्वाधिकार्ये च सति बेभिदिता बेभिदितुम बेभिदितव्यम इति भवति। अतएव अत्र शब्द ग्रहण सामर्थ्यात् अत्र काशिकाकारोऽपि कथयति यस्य इति संघात ग्रहण में तत् अथवा यस्य इति संघातस्य संपूर्णस्य। किन्तु अत्र किं भवति अलोन्त्यस्य इति सूत्रस्य प्रवृत्तिर्जायते। तेन अत्र अकारस्य लोपः न भवति। अलोन्त्यस्य इत्येतत् न भवति इति कथयति। अतो लोपः इत्यनेनैव तस्य सिद्धत्वात्। अतः अलोन्त्यस्य इति सूत्रस्य अत्र प्रवृत्तिर्न जायते इत्यर्थः। तो एवं रीत्या अत्र एतस्य विषये चर्चा अत्र जायते। तो एवं यस्य हलः इति सूत्र विषये अत्र विचारः अत्र जायते। हलः इति वा पंचमी निर्देशः। वा पंचमी निर्देशः इत्युक्ते अत्र एवं अत्र उच्यते। अत्र हलः इति वा पंचमी निर्देशः तत्र आदेः परस्य इति यकारो लुप्यते इति यावत्। अर्थात् हलः इति पंचमी निर्देशः भवति षष्ठी निर्देशोऽपि वर्तते। पंचमी निर्देशस्य तत्सत्त्वात् परस्य यद् विहितम् क्षम्यतां तत्र हलः इत्यत्र केवलं पंचमी विभक्ति भवति। तेन अधः आदेः परस्य इति सूत्रस्य प्रवृत्तिर्भवति। तत्र किं जायते तत्र परस्य यद् विहितं तत् तस्य आदेर्विद्यम्। अत्र य इति संघातस्य यद् ग्रहणम् अत्र कृतं वर्तते तस्य संघातस्य यद् आदिभूतः हल भवति यकारः तस्य लोपः जायते इति तात्पर्यं वर्तते। तेन अकारस्य अतुलोपः हि सूत्रेण लोपो भवति। आदेः परस्य इति यकारः अनेन लुप्यते। संघात ग्रहणं किं यदा यकार घटकस्य य इत्यस्य केवलं य मात्रस्यैव लोपः भवति तर्हि अत्र संघात ग्रहणस्य का आवश्यकता। तदा उच्यते ईर्षिता मव्विता। अत्र एतदर्थम् अत्र उच्यते। ईर्षिता इत्यत्र किं भवति मव्विता इत्यत्र किं भवति। अत्र ईर्षिता मव्विता इत्यत्र अत्र मव्यति इत्यतः संयोगान्तः अस्ति। तेन ज्वरत्वर इत्यादि सूत्रे अत्र वकारान्तः उदाहृतः वर्तते इति एतस्य तात्पर्यं वर्तते। तेन ईर्षिता इत्यत्र मव्विता इत्यत्र न दोषः स्यात् एतदर्थम् अत्र संघात ग्रहणम् अत्र कृतं वर्तते। अत्र
तत्र तात्पर्यम् एवं वर्तते। अत्र एतद्विषये अत्र ईर्षिता मब्बिता इत्यत्र ईर्ष्य धातु ईर्ष्यार्थः वर्तते, मब्य धातुः बन्धने अर्थे वर्तते। अत्र संघात्मकः यः शब्दः न भवति तर्हि अत्र लोपस्य प्रवृत्तिरेव न स्यात्। एतदर्थम् अत्र य इति संघातस्य ग्रहणम् अत्र कृतं वर्तते। हलः इति किं? लोलूयिता पोपूयिता। अत्र लोलूय इत्यत्र अचः परः यकारः भवति, यङः यकारः, एवं पूपूयिता इत्यत्र, अतः अत्र हलः इत्युक्तं वर्तते, न अत्र य इत्यस्य लोपः न जायते। एवं अत्र काशिकाकारः एतद्विषये विचारितवान्। अधुना वयं भाष्यग्रन्थं विचारयामः। अत्र भाष्यकारः कथयति, किमिदं यलोपे वर्णग्रहणम् आहुस्वित संघात ग्रहणम्। अत्र यस्य हलः इति सूत्रे अत्र यस्य इति पदेन केवलं यकारस्य ग्रहणं भवति, अथवा अत्र य अ इति समुदाय स्वरूपस्य यकारस्य ग्रहणं भवति। कश्चात्र विशेषः प्रश्नः भवति। अत्र कः विशेषः? यकारो वा लुप्येत, संघातो वा लुप्येत, किम् अत्र दोषः? अत्र किमिदम् इति विषये कैयटः कथयति, यदि आगन्तुना अकारेण निर्देशः ततो वर्णमात्रग्रहणम्, अन्यथा तो संघातग्रहणम् इति पक्षद्वयम्। अर्थात यकारः तत्र अनुनासिकः चेत् तर्हि आगन्तुकः तस्य लोपः स्यात्, तर्हि अत्र वर्णमात्रस्य ग्रहणं। चेत् सः अकारः अनुनासिकः नास्ति, अननुनासिकः वर्तते, तस्य लोपः एव न स्यात्, तर्हि संघातस्य ग्रहणम् इति धिया अत्र किमिदं यलोपे वर्णग्रहणम् आहोषित संघातग्रहणम् इति अत्र जिज्ञासा संजाता। भाष्यकारः उभयत्र प्रश्नं तत्र वाञ्छति, यत् वर्णलोपो वा भवेत् संघातलोपो वा भवेत्, कोऽत्र विशेषः? यकारस्य अभावस्तु स्यादेव। तदा उच्यते यलोपे वर्णग्रहणं चेत् धात्वन्तस्य प्रतिषेधः। यलोपे वर्णग्रहणं चेत् धात्वन्तस्य प्रतिषेधः स्यात्, धात्वन्तस्य लोपः न भवति एवं रूपेण अत्र उच्यते। यथा अत्र शुच शोके धातु, मव बन्धने धातु। अत्र शुच शोके धातोः मव बन्धने धातोः अत्र किं भवति? अत्र यदा अत्र एतस्मिन् विषये यदा वयं शुच धातोः मव धातोः अत्र तावत् अत्र अत्र यदा शुच इति शब्दात् अत्र एवं वर्तते, क्षम्यताम्, ईर्ष्य धातुः मव्य धातुः एवं ईर्ष्य ईर्षार्थे मव्य बन्धने। अत्र लट् तिप् शप् इति सर्वं सति, अथवा अत्र तिच् प्रत्यये कृते सति ईर्ष्य त्रिच् मव्य त्रिच् इति भवति। अत्र संघात ग्रहणं न चेत् स्यात्, वर्ण ग्रहणं स्यात्, तर्हि ईर्ष धातोः मव्य धातोः यः यकारः सः वर्णमात्र रूपः वर्तते। अत्र हलः ईर्ष इत्यत्र षकारात् परस्य, मव्य इत्यत्र वकारात् परस्य यकारस्य लोपः यस्य हलः इति सूत्रेण स्यात्।
तेन ईर्षितामव्यता इति रूप सिद्धि न स्यात् कथमपि। अतएव अत्र संघात ग्रहणम् उच्यते। अतः ईर्ष्य इति यकारः मव्यय इति यकारः संघातः नास्ति अपितु वर्णमात्रः वर्तते इति कृत्वा तत्र लोपः न प्रवर्तते यस्य हलः इति सूत्रेण इति धिया अत्र उक्तं वर्तते यत् संघात ग्रहणम् अत्र करणीयम्। एतदेव तत्र व्याख्यानम् अत्र कैयटः विदधाति। तदा उच्यते अस्तु तर्हि संघात ग्रहणम्। प्रश्नः भवति यदि संघात ग्रहणम् अन्त्यस्य लोपः प्राप्नुयात्, यतोहि षष्ठीनिर्दिष्टोऽन्त्यस्याल आदेशः स्यात् इति अलोन्त्यसूत्रस्य अर्थः। षष्ठीनिर्दिष्टः अत्र वर्तते यस्य इति, तस्य निर्देशात् अत्र अन्त्य अल् भवति, यकार घटकः हकारः तस्य लोपः स्यात् न तु यकारस्य। तदा उच्यते अन्तलोपः अत्र न भवितुम् अर्हति। सिद्धः अन्त्यस्य पूर्वेण, अर्थात अत्र अन्त्यस्य पूर्वेणैव सिद्धम्, तत्र आरंभ सामर्थ्यात् सर्वस्य भविष्यति। अन्त्यस्य लोपः तो लोपः इति सूत्रेण भवति। तेन अलोन्त्यस्य इति सूत्रस्य आवश्यकता नास्ति तत्र, अन्यथा अलोन्त्यस्य सूत्रेणैव सर्वत्र स्यात् लोपः, अत्र अतुलोप इति सूत्रस्य आवश्यकता एव स्यात्। तेन ज्ञायते तत्र आरंभ सामर्थ्यात् अत्र सर्वस्यैव लोपः भविष्यति इत्युच्यते। अर्थात हलन्ताङ्गस्य निमित्तं यो यः शब्दः तस्य लोपः अत्र तस्य अन्त्यस्य लोपः स्यात्, किन्तु अत्र आरंभ सामर्थ्यात् केवलम् अत्र संपूर्णस्य अत्र स्यात् न केवलम् अन्त्यस्य इति इत्येव उक्तम् वर्तते। अत्र विषये भाष्यकारः पुनः विचारयति। एवमपि तेन अतिप्रसक्तम् इति कृत्वा नियमः विज्ञास्यते यस्य हलः एव नान्यतः। तत्र नियमः एवम् अतिप्रसक्तम् इति कृत्वा नियमः विज्ञायेत। अर्थात हलः उत्तरस्य य शब्दस्यैव लोपः न तु अन्यतः परस्य लोपः। क्वमाभूत् लोलूयता योयूयता। अत्र यद्यपि यकारः वर्तते किन्तु हलः परः नास्ति अपितु अचः परः वर्तते इति तस्य लोपः न भवति। तदा उच्यते कैमर्थ्यात् नियमः भवति। कैमर्थम् इत्यस्य कः अर्थः? कः अर्थः यस्य इति किमर्थकम् तस्य भैवावः कैमर्थ्यकम्, अर्थात निष्प्रयोजनम् इत्यर्थः। न किमपि प्रयोजनं तस्य वर्तते। कैमर्थ्यात् नियमो न भवति, निष्प्रयोजनत्वादपि नियमः भवति इति तात्पर्यम्। उच्यते विधेयं नास्ति इति कृत्वा, अत्र विधेयं नास्ति इति कृत्वा तथा उच्यते। तदा उच्यते इह चास्ति विधेयम्, अस्ति अत्र विधेयम्। किं विधेयम् अस्ति? अन्त्यस्य लोपः प्राप्तः सर्वस्य विधेयः। अन्त्यस्य लोपः प्राप्तः सर्वस्य विधेयः। अत्र सर्वस्य एव लोपः स्यात्। एतद् विषये अत्र किंचित कथनं वर्तते अत्र उद्योतकारस्य। तत्र यः कैयट ग्रन्थः प्रश्न विषययोः सम्बन्धः अत्र भाव प्रत्यवाच्यः इति अत्र उच्यते। कैमर्थ्यक्यम् इत्यत्र अत्र शय प्रत्ययः वर्तते भावे अर्थे। तत्र विषय अत्र उच्यते किमर्थक शब्देन जिज्ञासा विषय प्रयोजनकम् उच्यते। किमर्थक शब्देन जिज्ञासा विषयक प्रयोजनकम् उच्यते, अर्थात एतस्याः जिज्ञासायाः यः विषय तस्य किं प्रयोजनम्। तदुत्तर भाव प्रत्ययेन जिज्ञासा प्रयोजनयोः सम्बन्धः कीदृशः? विषयी भाव रूपः उच्यते। प्रयोजन ज्ञाने ही न तज्जिज्ञासा, तदज्ञानं च तदभावात् सत्त्वे ही तज्ज्ञायेत इति निष्प्रयोजनत्वया तत्र फलितम्। अतएव अस्माभिः उक्तं कैमर्थक्यम् अर्थात निष्प्रयोजनत्वम्।
तत्र अत्र विचारः तत्र भाष्यकारः विददाति। तत्र अपूर्वः विधिः अस्तु नियमो वा। अत्र किं करणीयम्? हलः उत्तरस्य य इति समुदायस्य लोपः भवति इति विधिः वर्तते, अथवा हलः उत्तरस्य य संघातस्यैव लोपः इति नियमः वा क्रियते। चेदुच्यते अपूर्व एव विधिः अत्र भविष्यति, तर्हि एमपि अन्त्यस्य लोपः प्राप्नोति। किं कारणं? न हि लोपः सर्वापहारी, लोपः समुदायस्य न भवति, अतः कस्यचित् एकस्यैव वर्णस्य भवेत्। कस्य स्यात्? तर्हि अन्त्यस्य अलोन्त्यस्य इति रीत्या अन्त्यस्य प्राप्नोति। ननु च संघात ग्रहण सामर्थ्यात् सर्वस्य भविष्यति, यतो हि य शब्दस्य इति यस्य इत्युक्तं वर्तते, तर्हि सूत्र संघात ग्रहण सामर्थ्यात् सर्वस्य भविष्यति। कथम अत्र भवान् वदति केवलं तत्र अन्त्यस्य लोपः स्यात्, सर्वापहारी लोपः न भवति इति उच्यते? न उच्यते। एतस्मिन् विषये अत्र कैयटः किञ्चित् समादधाति, तद्विषये पूर्वं वदामः, अनन्तरं तत्र नागेशग्रन्थम्, अग्रे तावत् पुनः भाष्यग्रन्थं व्याख्यास्यामः। अपूर्व ए विधिः इति विषये कैयटः कथयति, नियमे हि श्रुतार्थ त्यागेन अश्रुतायाः अन्य निवृत्ते सामर्थ्यात् परिकल्पनम उक्तानुवाद दोषस्य प्राप्नोति। यदा अपूर्व विधि इत्युच्यते तत्र पूर्व विधिरस्तु नियमो वा इत्यत्र। तो नियमे तत्र अपूर्व विधि पक्षे तो कश्चन दोषः। नियमे हि श्रुतार्थ त्यागेन, श्रुतार्थ यतो अत्र विधौ एव श्रुतार्थ पालनं भवति। यस्य हलः इति सूत्रेण हलः उत्तरस्य यस्य लोपः भवति इति रूपेण यः श्रुतार्थः तस्य त्यागः भवति। श्रुतार्थ त्यागेन अश्रुतायाः अन्य निवृत्तेः सामर्थ्यात्, अश्रुतायाः अन्य निवृत्तेः सामर्थ्यात् परिकल्पनम्। अन्य निवृत्ति नियमः, अन्य निवृत्ति नियमः। तो अन्य निवृत्ते अश्रुतायाः अन्य निवृत्ते यस्य श्रवणं नास्ति, साक्षात् प्रतिपादनं नास्ति इत्यर्थः, तर्हि किं भवति? तस्य प्रकल्पनमेव भवति। तो एवं अश्रुतायाः अन्य निवृत्तेः अर्थात् नियमस्य सामर्थ्यात् परिकल्पनं किमस्ति? उक्तानुवाद दोषः प्राप्नोति। उक्तानुवाद दोषः अत्र प्राप्नोति। तत्र अश्रुतास्य परिकल्पनम् एवं तत्र श्रुतस्य त्यागः इति दोषः अत्र वर्तते। यत् एवमपि अन्त्यस्य लोपः प्राप्नोति, अर्थात् अलोन्त्ये परिभाषोपस्थानात् अपूर्वस्य विधेः असंभवात् विधि नियम संभवे च विधिरेव ज्यायान् इति नियमेन अत्र न्यायस्य अयम् अविषयः, अर्थात् तत्र एतस्य प्रवृत्तिरत्र न भवति इत्यर्थः। तेन अन्तस्य प्राप्नुयात्। अत्र संघात ननु च संघात ग्रहण सामर्थ्यात् सर्वस्य भविष्यति इति यत् कथनं वर्तते प्रश्न रूपेण, तद् विषये अत्र कैयटः कथयति, किं यस्य हलः इत्यस्य विधिरूपत्वं बाध्यताम् उत अलोन्त्यस्य इति परिभाषा बाध्यताम्। पारार्थ्यात् अप्रधानस्य परिभाषायाः त्यागः युक्तः, न तु प्रधानस्य विधिरूपस्य बाधनम् इति मत्वा अयं प्रश्नः वर्तते। एतस्य सर्वस्य अत्र विषय अत्र विचारः भवति। तत्र नागेशोऽपि किञ्चित् विचारयति। अत्र यत् कथनं वर्तते कैयटस्य, प्रधानस्य विधिरूपत्वात् बाधनं युक्तिसंगतं नास्ति। तद्विषये अत्र उच्यते विधिरूप बाधनं हि अत्र विधिरूप बाधनम् इति चेत् पाठः अत्र स्यात् कैयटस्य, तर्हि विधेः यद् रूपं विधित्वं तस्य बाधनम् इत्यर्थः भवति, किन्तु अत्र विधिरूपत्वस्य बाधनम् इत्युक्तं वर्तते, तत्र न कश्चन दोषः। इदम् उपलक्षणं भवति। नियमवादिना प्रधानस्य अतो लोपः इत्यतः हलः अनुत्तर विषये बाधः
कल्प्यः इत्यपि अत्र विचारः आयाति इति अत्र नागेशः सूचयति। अग्रे तत्र वर्तते कात्यायनग्रन्थः संघात ग्रहणं चेत क्यस्य विभाषायां दोषः, अर्थात संघात ग्रहणं चेत क्रियते तर्हि यदा क्यच प्रत्ययः भवति, क्यच प्रत्यये विभाषायां दोषः, क्यस्य विभाषा इत्यनेन इत्यत्र क्य इत्यनेन यकारः विशेष्यते, क्यस्य यः यकारः हलः परः तस्य विकल्पेन लोपः भवति। अत्र प्रयोगः भवति, अत्र समिद्धिता समिधिता इति प्रयोगः। समिधम आत्मानं समिधम इच्छति इति विग्रहे सुपात्मनः क्यच इति सूत्रेण अत्र क्यच प्रत्ययः भवति, समिध्य इति जायते। तो समिध्य शब्दात् अत्र त्रिच प्रत्यय, समिध्य इति धातु संज्ञायां जातं, समिध्य इति अत्र नाम धातु भवति, तस्मात् त्रिच प्रत्ययः। इडागमश्च समिध्य इ त्रि इति भवति। अत्र सूत्रं प्रवर्तते क्यस्य विभाषा, अर्थात हलः उत्तरस्य क्यस्य विकल्पेन लोपः भवति। क्यस्य इत्यत्र केवलं यकार मात्रम् अवशिष्यते, न तु संघात रूपम् अवशिष्यते। तेन क्यस्य यो यकारः हलः परः तस्य विभाषा लोपः भवति। अकारस्य तो अतो लोप इति नित्यः लोपः भवति। तेन अत्र समिद्धिता समिधिता इति भवति। अतो लोप इत्यनेन अकारस्य केवलं यमात्रस्य लोपः भवति तेन। अतः अत्र संघात ग्रहणं चेत् क्रियते तर्हि क्यस्य विभाषा इत्यत्रापि समुदायस्यैव ग्रहणं स्यात्। फलतः अत्र समिद्धिता इति रूपं न स्यात्, समिधिता इत्येव स्यात्। इष्यते इति रूपद्वयम्। संघात ग्रहणं चेत् क्यस्य विभाषां दोषः भवति। समिधिता समिधिता यदा लोपः तदा सर्वस्य लोपः स्यात्, यदा अलोपः तदा सर्वस्य अलोपः स्यात्। एवम् अत्र उच्यते। अर्थात् यदा लोपः न भवति कस्यापि लोपः न भवति, लोपः से संपूर्णस्य समुदायस्य लोपः स्यात्, तर्हि समिधिता समिधिता इति रूपस्य सिद्धिः न स्यात्। अत्रापि कैयट ग्रन्थः अवलोकनीयः वर्तते। कैयटः कथयति समिधम् इच्छति आत्मनः इति क्यच ततः त्रिच इडागमः। यह वर्णग्रहणे क्यस्य विभाषा इत्यत्र केन यकारः विशेष्यते, तेन क्यस्य यो यकारः हलपरः तस्य विभाषा लोपः भवति। अकारस्य तु अतो लोपः इत्यनेन नित्यः लोपः भवति। एवं यथेष्टं रूपद्वयं सिद्ध्यति। अर्थात् अतो लोपः इति सूत्रेण पक्षद्वये लोपः, अर्थात् यलोपपक्षेपि यलोपाभावपक्षेपि लोपः भवति। तेन यदा यकारस्य लोपः तदा समिधिता इति रूपं, यदा केवलं यकारस्य लोपः न भवति केवलं अतो लोपः इति सूत्रेण यघटकस्य अकारस्यैव लोपः तदा समिद्धिता इति रूपं भवति। संघात ग्रहणे तु अत्र यस्य हलः इत्यनेन येन प्राप्तिनायेन अतो लोपः बाध्यः स्यात्, यलोपोऽपि क्यस्य विभाषा इति विकल्पेन बाध्यः, ततश्च पक्षे संघातस्यैव श्रवणं प्राप्नोति। अर्थात् तत्र समेद्धिता इति समिध्येता इति रूपं स्यात्, न तु समिद्धिता इति रूपं स्यात्। तो ए पक्षे संघातश्रवणं स्यात्। नित्य यलोपवत् अल्लोपस्यापि विकल्पेन बाधनात्। यथा अत्र यलोपस्य बाधा भवति तथा अल्लोपस्यैव बाधा स्यात्। एतच्च न धातु लोप इत्यत्र प्रत्याख्यानाय यस्य इति योग विभागः व्याख्यातः तम अनाश्रित्य उक्तं वर्तते। तदाश्रये अल्लोपस्य सिद्धत्वात् क्यस्य इति कण्ड्वादि यकोपि ग्रहणं केचित् इच्छन्ति, कितः य शब्दस्य ग्रहणे तात्पर्यात् ककारस्य अनुबन्धस्य आदित्वं तत्र अविवक्षितम् इति ते कथयन्ति।
एतत् अपरे तु एवं नेच्छन्ति। आदिभूत ककारानुबंध निर्देशे सति आदित्वस्य अविवक्षायां प्रमाणाभावात् लक्ष्यस्य तथा शिष्टैः अप्रदर्शनात् एवं रीत्या अत्र संघात ग्रहणं न करणीयम् इति कश्चन वदति। तद विषये अत्र भाष्यकारः सम्यक्तया व्याख्यानाति कथयति। आदेः परवचनात् सिद्धम्, अर्थात अत्र यद्यपि संघातस्य ग्रहणं भवति किन्तु हलः इति पंचमी वर्तते, तस्माद् इत्युत्तरस्य इत्यस्य सत्त्वात् तत् उत्तरस्य इति सम्पद्यते। अनन्तरम् आदेः परस्य इत्यस्य प्रवृत्तिर्भवति, तेन परस्य यद्विहितं तत्तस्यादेरबोध्यम् इति रीत्या अत्र वेभिद्य ईत्रि इत्यवस्थायाम् अत्र य घटकस्य यकारस्यैव लोपः भवति आदेः परस्य इति सहकारेण, न तु अकारस्यापि। अकारस्य च अतो लोपः इति सूत्रेण लोपः, तेन वे विदिता, वे विदितव्यं, वे विदितुम् इत्येते प्रयोगाः अत्र सिद्ध्यन्ति, न कश्चन दोषः भवति इति संघात ग्रहण विषये उक्तं वर्तते। अत्र पुनः विचारः करणीयः भवति, यतो हि पक्षद्वयं पूर्वम् उपस्थापितम् आसीत्, वर्णग्रहणं वा संघातग्रहणं वा। तत्र वर्णग्रहणे ये दोषाः ते उद्भाविताः, संघातग्रहणे ये दोषाः ते उद्भाविताः, तेषां समेषां समाधानं विधाय संघातग्रहणं करणीयम् इति तत्र स्वीकृतं वर्तते। अनन्तरं भाष्यकारः पुनः कथयति, अथवा पुनरस्तु वर्णग्रहणं, केवलं वर्णग्रहणस्यैव वर्णग्रहणं करणीयं। ननु चोक्तं यलोपे वर्णग्रहणे चेत् धात्वन्तस्य प्रतिषेधः, धात्वन्तस्य मव्य ईर्ष इत्यत्र दोषः स्यात्। उच्यते नैष दोषः, तत्र दोषः न भवति। कथं? यतो हि यस्य हलः इत्यत्र अङ्गस्य अनुवृत्तिर्भवति, अङ्गात् इति वर्तते, न वै अङ्गादिति पंचम्यस्ति। अत्र अङ्गात् इति पंचमी नास्ति। एवं तर्हि अङ्गस्य इत्यत्र सम्बन्धषष्ठी विज्ञायते, अर्थात् हलः उत्तरस्य अङ्गावयवस्य यकारस्य लोपः भवति। अत्र मव्य इत्यत्र हलः उत्तरः यः यकारः सः अङ्गावयवः नास्ति इति कृत्वा तस्य लोपः न भवति। एवं तर्हि अङ्गस्य इति सम्बन्धषष्ठी विज्ञायते, अङ्गस्य यो यकारः तस्य लोपः भवति। किञ्च अङ्गस्य यकारः यस्मिन्नङ्गम् इत्येतद् भवति इत्यर्थः। तात्पर्यं किं भवति? वेभिद्य इत्यत्र अत्र तिप् प्रत्यये परे, त्रिच प्रत्यये परे यदा अंग संज्ञा भविष्यति तदा कस्य भविष्यति? वेभिद्य इति समुदायस्य अंग संज्ञा भवति। तो तस्मिन् तत्र यह प्रत्यय यस्मात् क्रियते तदादि शब्दस्वरूपम् अत्र किं विस्यात्? अत्र वेभिद्य इति समुदायः स्यात्। तर्हि तस्मिन् समुदाये अत्र अंगावयवः यकारः स्यात् प्रत्ययत्वात्, यस्मिन् नङ्गम् इत्येतद् भवति, कस्मिंश्चित् एतद् भवति। तो कस्मिंश्चित् एतद् भवति अर्थात प्रत्यये परे भवति, अर्थात प्रत्यय हेतुकत्वात् अंग व्यपदेशस्य। तदा उच्यते, प्रश्नः भवति, अत्र समुदायः प्रत्ययः अंगस्य निमित्तं, समुदायः प्रत्ययः अंगस्य निमित्तं भवति, न तु यकार मात्रस्य। तर्हि कथं भवान् कथयति? अत्र यकार मात्रे अत्र प्रत्यय अत्र अंगत्वं स्यात्।
तदा उच्यते अकारे लुप्ते यकार मात्रस्य प्रत्ययत्वात् अदोषः। कारणं किं भवति? यः शिष्यते सः लुप्यमानार्थाभिधायी इति नियमः। यदा य घटकस्य अकारस्य अतो लोपः इति सूत्रेण लोपः भवति तदा अत्र अवशिष्टः यकारः एव प्रत्ययस्य प्रातिनिध्यं विदधाति। इति कृत्वा अङ्गस्य तत्र अवयवः भवति, तस्य लोपः भविष्यति, न कश्चित् दोषः वर्णमात्रग्रहणेऽपि। तात्पर्यं किमस्ति? अत्र वर्णविषये अत्र यस्याला इत्यत्र वर्णग्रहणपक्षोऽपि साधुः अथ च संघातग्रहणपक्षोऽपि साधुः। वस्तुतः अत्र भाष्यकारेण यः प्रथमः पक्षः समर्थितः सः सिद्धान्ततः उचितः वर्तते इति तात्पर्यमस्य एतस्य। इति एवं रूपेण अत्र विचारः प्रकटितः। काशिकाकारेण प्रथमः पक्षः एव अङ्गीकृतः, द्वितीयः पक्षः नाङ्गीकृतः। भाष्यकारेण कैयटेन नागेशेन च अत्र पक्षद्वयं समर्थितम् इति अनेन ज्ञायते, किन्तु प्रथमः पक्षः अधिकः ज्ञायान् इति मन्तव्यम्। अग्रे तावत् सूत्रं वर्तते णेरनिटि। णेरनिटि इति सूत्रविषये कथं विचारयति काशिकाकारः तावत् वयं पश्यामः। काशिकाकारः एतद्विषये कथयति, अनिडादावार्धातुके परे णेर्लोपः भवति। अनिडादौ आर्धातुके परे, अर्थात यह आर्धातुक संज्ञकः प्रत्ययः इडादिः न भवेत्, तस्मिन् परे णेर्लोपः भवति। अत्र उच्यते इयङ् गुण वृद्धि दीर्घाणाम् अपवादः। इयङ् अत्र एवं एतस्य विषये उच्यते यत् एवं एतत्सूत्रम् अत्र कस्य कस्य अवाधः भवति? यङ् यण् गुण वृद्धि दीर्घाणाम्। यङ् यण् गुण वृद्धि दीर्घाणाम् अयम् अपवादः। यथा अततक्षत इत्यत्र, अररक्षत इत्यत्र। अत्र किम् अस्ति? अत्र अततक्षत इत्यत्र अत्र चङः ङित्वात् गुणस्य अत्र अप्रसंगः, संयोगपूर्वत एरनेकाचः इति यणोपि अप्रसंगः। अत्र एतस्य इयङ् इत्येव विषयः भवति। अत्र चङि परे अत्र णी स्यात्, अत्र इयङ् स्यात्। एवमेव अररक्षत इत्यत्र बोधम्। तो इयङ् इत्यस्य प्रसंगः। आटिटत् इत्यत्र आशिषत् इत्यत्र यणः प्रसंगः वर्तते। एवं कारणा हारणा अत्र तावत् गुणस्य प्रसंगः भवति। कारकः हारकः इत्यत्र दीर्घस्य प्रसंगः भवति, दीर्घः स्यात्, क्षम्यतां वृद्धिः स्यात्, वृद्धेः प्रसंगः भवति। कार्यते हार्यते इत्यत्र किं स्यात्? अत्र कारी अत्र दीर्घः स्यात्। एवं गीप्सति इत्यत्रापि। तो एवं रूपेण एते प्रयोगाः अत्र दत्ताः सन्ति। तो अत्र इयङ् इत्यस्य अततक्षत् अररक्षत्, यण् इत्यस्य आटिटत् आशिषत्, गुण इत्यस्य कारण हारण, वृद्धि इत्यस्य कारकः हारकः। यतो हि कारी अक हारी अक इत्यत्र यण् प्रसंगः स्यात्। कार्यते
न कारी अक हारि अक अत्र क्षम्यताम् अत्र यतोहि अत्र णित् वर्तते अचोणिति अत्र वृद्धिः स्यात्। एवं कारी अन हारि अन इत्यत्र गुणः स्यात् यतोहि युच् प्रत्ययः अत्र वर्तते। एवमेव कार्यते हार्यते इत्यत्र कारी अते हारि यते इत्यत्र दीर्घः स्यात्। एवं अत्र दीर्घ विधायकम किम सूत्रम वर्तते येन दीर्घस्य अत्र प्रसंगः प्राप्नुयात् तदुच्यते। तत्सूत्रमस्ति अत्र अकृत सार्वधातुकयोः। एतत् सूत्रं कथयति यत् अजन्ताङ्गस्य दीर्घः भवति यादौ प्रत्यये परे। अत्र यादि प्रत्यय अत्र वर्तते। अत्र यकार है यक प्रत्यय और कारी हारि इति वर्तते। अत्र कारी घटकस्य इकारस्य अत्र दीर्घः स्यात्। तेन कारीयते हारीयते इति रूपं स्यात् न तु कार्यते हार्यते इति अत्र दीर्घ विषय चिन्तनं वर्तते। एवं गीप्सति इत्यत्रापि बोध्यम्। अत्रापि तथैव स्यात्। गींशति त आग्रापि वृथामीत् इत्यनेन इत्त्वं भवति। अज्जनगवां सनि इत्यत्र दीर्घ प्रसंगः स्यात् तद्विषये इत्थम् उक्तम्। दीर्घस्य अत्र त्रीणि उदाहरणानि सन्ति। कार्यते हार्यते गीप्सति इति। वृद्धेः तत्र उदाहरणद्वयं कारकः हारकः। गुणस्य अत्रापि उदाहरणद्वयं कारण हारण। एवं यणः अपि अत्र उदाहरणद्वयम् आटिटत् आशिषत् इति। इयङः अपि उदाहरणद्वयम् अततक्षत् अररक्षत् इति। तो इत्थम् अत्र बोध्यम्। अनिटीति किं कारयिता हारयिता। यतोहि अत्र इडागम विशिष्टः त्रिच वर्तते। तो अनिडादौ आर्धातुके परिणास् इति कृत्वा अत्र न प्रवर्तते इत्यर्थः। तो एवं अडेरनिट् इति सूत्र विषये अत्र काशिका ग्रन्थे प्रतिपादितम्। अधुना वयं तत्र भाष्य ग्रंथं पश्यामः। भाष्यकारः अडेरनिट् इति सूत्रस्य मुख्यानि उदाहरणानि न दर्शितानि। केवलम् अनिट् ग्रहण विषये एव अत्र चिन्तयति। कथयति अनिटीति किमर्थम्। अनिटीति ग्रहणं किमर्थं कृतं वर्तते। तत्र उदाहरणं तथैव दत्तम्। अत्रापि कारयिता कारयितुम् इत्यत्र अत्र यतोहि सेट् कः त्रिच वर्तते तुमुन् वर्तते। अत्र चेत् अत्र अनिट् इति न स्यात्। तर्हि अत्रापि किं भवेत् णेर्लोपः स्यात्। तेन अत्र कारिता कारितुम् इति रूपं स्यात् न तु कारयिता कारयितुम् इति। तदर्थम् अत्र अनिट् इति कथितं वर्तते। भाष्यकारः एतद् विषये कथयति अनिट् इति शक्यम् अवक्तुम्। अर्थात् अनिट् इति न कथनीयं सूत्रे। तर्हि प्रश्नः भवति कस्मान्न भवति कारयिता कारयितुम् इति। एतत् सिद्धि कथं स्यात्। उच्यते निष्ठायां सेटि इत्येतत् नियमार्थं भविष्यति। निष्ठायां सेटि इति सूत्रं नियमार्थं भविष्यति। निष्ठायामेव सेटि णेर्लोपः भवति। निष्ठायां सेटि यत् सूत्रं वर्तते तत् सूत्रं नियमार्थं भविष्यति न तु विध्यर्थम्। कीदृशः नियमः स्यात्। निष्ठायाम् एव सेटि णेर्लोपः। सेटि निष्ठा परे एव णेर्लोपः भवति अन्यत्र न भवति। तर्हि अन्यः कश्चन प्रत्ययः भूतः यः सेट् कः वर्तते तत्र णेर्लोपः भवितुम् अर्हति। तत्रापि णेर्लोपः न भवति। केवलं निष्ठा सेट् एव णेर्लोपः भवति। तेन अत्र न कश्चन दोषः स्यात्। इत्येवं रूपेण सर्वं भविष्यति।
तत्र क्वमाभूत कारयिता कारयितुम् अत्र न भविष्यति। तर्हि एवं भूतः योग विभागः करणीयः, अनिट् इति ग्रहणं न करणीयम् इति प्रतिपादितम्। अनेन अनिट् इति इत्यस्य प्रत्याख्यानं भवति भाष्यद्वारा। अग्रे भाष्यकारः तत्र अथवा इति पदेन किंचित कथयति। किं कथयति? उपरिष्टात् योग विभागः करिष्यते। कथं भूतः योग विभागः करणीयः? इदमस्ति निष्ठायां सेटि जनिता मंत्रे शमिता यज्ञे ततः आय। एवं तत्र योग विभागः क्रियते। यतो हि निष्ठायां सेटि इत्यस्य अनन्तरम् एतत् सूत्रं वर्तते। एवमेव तत्र निष्ठायां सेट् इति सूत्रस्य अनन्तरं तावत् अत्र जनिता मंत्रे शमिता यज्ञे इति सूत्रं वर्तते। एतेषां सूत्राणां तथा स्वरूपं वर्तते एव। अत्र किं भवति? अत्र यः योग विभागः अत्र क्रियते निष्ठायां सेटि जनिता मंत्रे शमिता यज्ञे। ततः यत् सूत्रम् अग्रे अयामन्ताल्वायेतिष्णुषु इति वर्तते, तत्र अय इति योग विभागः करिष्यते। तेन किं जायते? अनेन सिद्ध्यति किम्? तदा उच्यते अयादेशः भवतीणेः सेट्। तत्र सेटि प्रत्यये परे णेः अयादेशः भवति। ततः आम आमन्त्याल्वायेतिष्णुषु इति भवति। तत्र ऐत्यस्य अनुवृत्तिर्भवति। तेन न कुत्रापि दोषः। अनया रीत्या अत्र रणेरनिट् इति सूत्रे अनिट् इति ग्रहणस्य प्रत्याख्यानं भाष्यकारः विविधरीत्या विदधाति। विविधरीत्या तत्र उपायद्वयेन अथवेत्यादिना पूर्वेण च अत्र कश्चन विचारः प्रवर्तते। किम्? अनेन भाष्य विवेचनेन णेरनिट् इति घटकस्य अनिट् इति भागस्य प्रत्याख्यानं भवितुमर्हति वा न वा भवितुमर्हति इति प्रश्नः। यद्यपि अत्र एतद् विषये कैयटः कथयति सेट्टेव निष्ठायाम् इति नियमः न भविष्यति अनिटः निष्ठायाः अभावात् इत्येवम् उक्तम्। अत्र वस्तुतः एतत् यत् प्रतिपादनं वर्तते तत् प्रतिपादनं किं पाणिनेः दृष्टौ न आसीत्? तेन भाष्यकारः एवं व्याख्याति। अथवा आसीत् तथापि णेरनिट् इत्यत्र अनिट् ग्रहणं कृतवान् पाणिनिः चेदित्थम् उच्यते तत्सर्वं आसीत् न आसीत् इति पूर्वं पक्षः गृह्यते। न आसीत्, अतएव अनिट् इति कथनं सूत्रकारेण कृतम्। तदा ऋषित्वहानि पाणिनिः अपि महर्षि इति पदेन उच्यते। तर्हि ऋषयः सर्वं पश्यन्ति इति कृत्वा अयं विषयः तेषां दृष्टौ आसीत् इति मन्तव्यम्। तर्हि किमर्थम् अनिट् इति पदं तत्र उक्तं तैः सूत्रे उपदिष्टं? तद्विषये उच्यते पाणिनेः अयं सिद्धान्तः यत् सरलया पद्धत्या एव व्युत्पत्ति ज्ञानं भवेत् जनानाम् अनेन शास्त्रेण। अतः विविध व्याख्यानेन तत् वारणं
अत्र यद्यपि भवितुमर्हति तस्य प्रत्याख्यानं भवितुमर्हति, किन्तु प्रत्याख्यानाय यः आयासः बुद्धेः कृतः वर्तते सोऽपि गौरवः एव इति कृत्वा अत्र ज्ञानकृत गौरवस्यापि गौरवत्वात् तद्दृष्ट्या सरलबोधाय च अडेन अनिट् इति सूत्रे अनिट् ग्रहणम् एव परम् इति विज्ञैः विचारणीयम्। अनया रीत्या अडेन अनिट् इति भागस्य प्रत्याख्यानं न भवति इति मन्तव्यम्। एतद् विषये अस्माभिः बहुवारं प्रतिपादितं यत् भाष्यकारस्यापि अयमेव आशयः, यत् यद्यपि तर्कैः वयं तस्य पदस्य प्रत्याख्यानं कर्तुं शक्नुमः तथापि तस्य प्रत्याख्यानो न भवति। अतएव भाष्यकारेणापि कथितं वर्णेनाप्यनर्थकेन न भवितव्यं किम् इयता सूत्रेण। तो यदा वर्णेनापि अनर्थकेन न भवितव्यं तर्हि एतस्य अनिट् इति भागस्य प्रत्याख्यानं कथं भवितुमर्हेत्। तो केवलं वाग्विलासः अनया रीत्यापि भवितुमर्हति, किन्तु सरलतया बोधनाय ज्ञानकृत गौरवापेक्षया उच्चारणकृतं गौरवं तत्र गौरवं न भवति फलमुखस्य दोषस्य तत्र स्वीकारात् फलमुखस्य गौरवस्य स्वीकारात् इति कृत्वा एतस्य प्रत्याख्यानं भवति इति मन्तव्यम्। अस्तु, सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।